अथर्ववेदे तृतीयाष्टके अष्टमोऽध्यायः। इदमुत्यत्पुरुतमम् पुरस्ताज्योतिस्तमसो वयुनावदस्थात् नूनम् दिवो दुहितरो विभातीर्गातुम् कृणवन्नुषसो जनाय अस्थुरुचित्रा उषसः पुरस्तान्मिता इव स्वरवोध्वरेषु यो व्रजस्य तमसोद्वारोच्छन्तेरौरञ्छुजः पावकाः उच्छन्तेरद्यचितयन्तभोजान्द्राधोदेयायोषसो मघोनीः अचित्रे अन्तः पणयः स सन्तबुध्यमानास्तमसो विमध्ये कुवित्सदेवीः सनयो नवो वायामो बभूयादुषसो वो अद्य येनानवग्वे अङ्गिरे दशग्वे सप्तास्ये रेवतीरेव दूषा यूयम् हि देवीरऋतयुग्भिरश्वैः परिप्रयाथ भुवनानि सद्यः प्रबोधयन्तीरुषसः ससन्तम् द्विपाच्चतुष्पाच्च रथाय जीवम् क्व स्विदासाङ्गतमा पुराणीयया विधाना विदधुर्भूणाम् शुभम् यच्छुभ्रा उषसश्चरन्ति न विज्ञायन्ते सदृशीरजुर्याः ता घाता भद्रा उषसः पुरासुरभिष्टिद्युम्नाऋतजातसत्याः यास्वीजादशमान उक्थैस्तुवञ्छम् सन्द्रविणम् सद्य आप ता आचरन्ति समना पुरस्तात्समानतः समनापप्रधानाः ऋतस्य देवीः सदसो बुधानागवान्न सर्गा उषसो जरन्ते ता इन्वे एव समना समानीरमीतवर्णा उषसश्चरन्ति गुहन्तीरभ्वमसितम् वृषद्भिः शुक्रास्तनोभिः शुचयोरुचानाः रजिन्दिवो दुहितरो विभातीः प्रजावन्तम् यच्छतास्मासु देवीः स्योनादावः प्रतिबुध्यमानाः सुवीर्यस्य पतयः स्याम तद्वो दिवो दुहितरो विभातीरुपब्रुव उषसो यज्ञकेतुः वयम् स्याम यशसो जनेषु तद्यौश्च धत्ताम् पृथिवी च देवी प्रतिश्यासूनरीजनीव्युच्छन्ति परिस्वसुः दिवो अदर्शि दुहिता अश्वेव चित्रा ऋषि माता गवामृतावरी सखा भूरश्विनो रुषाः उत सखास्यश्विनो ऋतमाता गवामसि उतोषो वस्व ईशिषे यावयद्वेषसन्त्वाचिकित्वित्सो नृतावरि प्रतिस्तोमैरभुत्स्महि प्रतिभद्रा अद्रक्षत गवाम् सर्गानरश्मयाः ओषा अप्रा उरुज्रयाः आपपृषे विभावरिव्या आवर्ज्योतिषातमाः उषो अनुस्वधामव आद्यान्तनोषि रश्मिभिरान्तरिक्षमुरुप्रियम् उषः शुक्रेण शोचिषा तद्देवस्य सवितुर्वार्यम् महद्वृणीमहे असुरस्य प्रचेतसः छर्दिर्येन दाशुषे यच्छदित्मना तन्नो महाङ्गुदयान् देवो अक्तुभिः दिवो धर्ता भुवनस्य प्रजापतिः पिशङ्गम् रापिम् प्रतिमुञ्चते कविः विचक्षणः प्रथयन्नापृणन् दुर्वजीजनत्सविता सुम्नमुख्यम् आप्रारजांसि दिव्यानि पार्थिवा श्लोकम् देवः कृणुते स्वायधर्मणे प्रबाहो अस्राक्सविता सवीमनि निवेशयन् प्रसुवन्नक्तुभिर्जगत् अदाभ्यो भुवनानि प्रचाकषद्व्रतानि देवः सविताभिरक्षते प्रास्राग्बाहो भुवनस्य प्रजाभ्यो धृतम् व्रतो महो अज्मस्य राजति त्रिरन्तरिक्षम् सविता महित्वना त्रिरजांसि परिभोस्त्रीणि रोचना तिस्रो दिवः पृथिवीस्तिस्र इन्वति त्रिभिर्व्रतैरभिनो रक्षतित्मना बृहत्सुम्नः प्रसवीता निवेशनो जगतस्थातुरुभयस्य यो वशी स नो देवः सविता शर्म यच्छत्तस्मे क्षयाय त्रिवरोऽथमम् हसः आगम् देव ऋतुभिर्वर्धतु क्षयम् दधातु नः सविता सुप्रजामिषम् सनाः क्षपाभिरहभिश्च जिन्वतु प्रजावन्तम् रजिमस्मे समिन्वतु
अभूद्देवः सविता मन्द्यो न इदानीमह्न उपवाच्यो नृभिः वियोरत्ना भजति मानवेभ्यः श्रेष्ठम् नो अत्र द्रविणं यथा ददत् देवेभ्यो हि प्रथमं यज्ञेभ्यो मृतत्वं सुवसि भागमुत्तमम् आदिद्दामानं सवितर्व्योर्नुषेनोचीनाजीविता मानुषेभ्यः अचित्ये यच्च क्रमादैव्ये जने दीनैर्दक्षैः प्रभूते पूरुषत्वता देवेषु च सवितर्मानुषेषु च त्वन्नो अत्र सुवतादनागसः न प्रमिये सवितुर्दैव्यस्य तद्यथा विश्वम् भुवनम् धारयिष्यति यत्पृथिव्या वरिमन्ना स्वम् गुरिर्वर्ष्मम् दिवः सुमति सत्यमस्य तत् इन्द्रज्येष्ठान् बृहद्भ्यः पर्वतेभ्यः क्षयाङ्गेभ्यः सुमसि पस्त्यावतः यथा यथा पतयन्तो विजे विर एवैव तस्थुः सवितः सवायते ये ते त्रिरहन् सवितः सवासो दिवे दिवे सौभगमा सुवन्ति इन्द्रोऽद्या वा पृथिवी सिन्धुरद्भिरादित्यैर्नो अदितिः शर्म यंसत् को वस्त्राता वसवः को वरूताद्या वा भूमि अदितेऽत्रासीथान्नः स हीयसो वरुणमित्रवर्तात् को वोध्वरे वरिवोधाति देवाः प्रयेधामानि पूर्व्याण्यर्चान्वियतुच्छान्वियोतारो अमूराः विधातारो वितेदधुरजस्रा ऋतधीतयोरुरुचन्त तस्माः प्रपस्त्या आमरितिम् सिन्धुमर्कैः स्वस्तिमीळे सख्याय देवीम् उभे यथा नो अहनि निपात उषासा नक्ता करतामदब्धे यर्यमा वरुणश्चेति बन्था विशस्पतिः सुभिदम् गातुमग्निः इन्द्रा विष्णो नृपदुषुस्तवा नाशर्मनो यन्तमम वद्वरोथम् आपर्वतस्य मरुता ममांसि देवस्य त्रातुरौ रिभगस्य पात्पतिर्जन्यादम्भसो नो मित्रो मित्रियादुतन उरुष्येत् नो रोदसी अहिना बुद्ध्येनस्तु वीतदेवी अप्येभिरिष्टैः समुद्रम् न सञ्चरणे स निश्यवो घर्मस्वरसो नद्यो अपौरन् देवैर्नो देव्यदितिर्निपातु देवस्त्रातात्रायतामप्रयुच्छन् न हि मित्रस्य वरुणस्य धासि मर्हामसि प्रमियंसान्वग्नेः अग्निरेषेपथम् यस्याग्निर्महः सौभगस्य तान्यस्मभ्यम् रासते उषो मघोन्यावह सूनृते वार्या पुरो अस्मभ्यम् वाजिनीवति तत्सु नः सविता भगो वरुणो मित्रो अर्यमा इन्द्रो नो राधसागमत् महीद्या वा पृथिवी इह ज्येष्ठे रुचा भवताम् श्रुतयद्भिरर्कैः यत्सीम् वरिष्ठे बृहते विमिन्वन् ध्रुवद्धोक्षापप्रधानेभिरेवैः देवी देवेभिर्निरते यत्रैरमिनति तस्थतु रुक्षमाणे ऋतावरे अद्रुहा देवपुत्रे जिज्ञस्य नेत्री श्रुतयद्भिरर्कैः स इत्स्वपा भुवनेष्वासय इमे द्यावा पृथिवी जजान उर्वी गभीरे रजसि सुमेके अवंशे धीरः शच्यासमैरत् नो रोदसी बृहद्भिर्नो वरोथैः पत्नीवद्भिरिषयन्ते सजोषाः उरोची विश्वे इदते निपातम् धिया स्यामरथ्यः सदासाः प्रवाम् महिद्यवी अभ्युपस्तुतिम् भरामहे शुचि उपप्रशस्तये पुनाने तन्वा मिथस्वेन दक्षेण राजथः ऊह्याथे सनादृतम् महिमित्रस्य साधथस्तरम् ते विप्रतीऋतम् परियज्ञम् निषेदथुः क्षेत्रस्य पतिना वयम् हितेनेव जयामसि गामश्वम् पोषयित्वा सनो मृळातीदृशे क्षेत्रस्य पते मधुमन्तमूर्मिन्धेनुरिपयो अस्मासु धुक्ष्व मधुश्च्युतम् घृतमिव सुपूतमृतस्य नः पतयो मृळयन्तो मधुमतीरोषधीर्द्याव आपो मधुमन्नो भवत्वन्तरिक्षम् क्षेत्रस्य पतिर्मधुमान्नो अस्परिष्यन्तो अन्वेनम् चरेम
शुनम् बाहाः शुनन्नरः शुनम् कृषतुराङ्गलम् शुनम् वरत्रापध्यन्ताम् शुनमष्ट्रामुदिङ्गया शुनासीराविमाम् वाचञ्जुषेथाम् यद्दिवि चक्रथुः पयाः तेनैमामुपसिञ्चतम् अर्वाचे सुभगे भवसि ते वन्दामहे त्वा यथा नः सुभगाससि यथा नः सुफलाससि इन्द्रः सीतान्निगृह्णातु ताम् पूषानुयच्छतु सा नः पयस्मती दुहामुत्तरामुत्तराम् समाम् शुनन्नः फाला विकृषन्तु भूमिम् शुनङ्गीनाशा अभियन्तु बाहैः शुनम् पर्जन्यो मधुनापयोभिः शुनासीरा शुनमस्मासु दत्तम् समुद्रादूर्निर्मधुमाङ्गुदारदुपाम् शुना सममृतत्वमानट् घृतस्य नाम गुह्यम् यदस्ति जिह्वा देवानाममृतस्य नाभिः वयम् नाम प्रब्रमाम घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्माषणवच्छस्य मानम् चतुःशृङ्गोपमीद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरो रवीति महो देवो मर्त्याम् आविवेश त्रिधा हितम् पणिभिर्गुह्यमानम् गविदेवासो घृतमन्वविन्दन् इन्द्र एकम् सूर्य एकम् जजानवेनादेकम् स्वधया निष्टतक्षुः एता अर्षन्ति हृद्यात् समुद्राच्छतौरजा रिपुणानावचक्षे घृतस्य धारा अभिचाकशीमि हिरण्ययो वेतसो मध्य आसाम् सम्यक् स्रवन्ति सरितो रथेना अन्तर्हृदा मनसा पूयमानाः एते अर्षन्त्योर्मयो घृतस्य मृगा इव क्षिपणोरीषमाणाः सिन्धोरिव प्राध्वनेषु घनासो वातप्रमियः पतयन्ति जह्वाः घृतस्य धारा अरुषो न वाजीकाष्ठाः भिन्दन्नोर्मिभिः पिन्वमानः अभिप्रवन्तसमने पयोषाः कल्याण्या अस्मयमानासो अग्निम् घृतस्य धारा स्वनिधो न सन्तताजुषाणो हर्यति जातवेदाः कन्या इव वहतु मे तवाउ अन्यञ्जाना अभिजाकशीमि यत्र सोमः सूयते यत्र यज्ञो घृतस्य धारा अभिदत्तवन्ते अभ्यर्षतसुष्टुतिम् गव्यमाजिमस्मासु भद्राद्रविणानि दत्त इमम् यज्ञम् नयत देवताः नो घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वम् भुवनमधिश्रितमन्तः समुद्रे हृद्या अन्तरायुषि अपामनीके समिथेय आभृतस्तमश्यामवधुमन्तन्त ऊर्मिम् अपोध्यग्निः समिधा जनानाम् विश्वेश्वर विरूपाक्ष विश्वरूप सदाशिव शरणम् भवभूतेश करुणाकर शङ्कर हरशम्भो महादेव विश्वेशामरवल्लभ शिवशङ्कर सर्वात्मन्नीलकण्ठ नमोऽस्तु ते मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय सर्वाय महादेवाय ते नमः उग्रायोग्राघनाशाय भीमाय भयहारिणे ईशानाय नमस्तुभ्यम् पशूनाम् पतये नमः दशसप्त च नामानि मण्डलान्तेषु यः पठेत् स शिवस्य पदम् गत्वा शिवलोके महीयते नास्ति मृत्युभयम् तस्य पापरोगादि किञ्चन यज्ञेशाच्युत गोविन्द माधवानन्द केशव कृष्ण विष्णो ऋषिकेश वासुदेव नमोऽस्तु ते कृष्णाय गोपीनाथाय चक्रिणे मुरवैरिणे रुक्मिणीशाय गोपाय गोविन्दाय नमो नमः साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानाम् ऋग्वेदाय नमो नमः हरिहर शिवशङ्कर वामन वासुदेव विरामस्तावत् विश्वेश्वराय नमः हरिः ओम् ॐ श्रीगुरुभ्यो नमः हरिः ओम् अपोऽध्यग्निः समिधा जनानाम् प्रतिधेनुमिवायते मुषासम् यह्वा इव प्रभयामुज्जिहानाः प्रभानमस्य स्रतेनाकमच्छ अपोऽधिहोताय यथाय देवानूर्ध्वो अग्निः सुमनाः प्रातरस्थात् समिद्धस्य ऋषरदर्शिपाजो महान् देवस्तमसो निरमोचि यदीङ्गणस्य रशनामजीगः शुचिरङ्के शुचिभिर्गोभिरग्निः आद्दक्षिणा युज्यते वाजयन्त्युत्थानामूर्ध्वो अधयज्जुहोभिः
अग्निमच्छादेवयताम् मनांसि चक्षूंषि वसूर्ये सञ्चरन्ति यदीं सुवाते उषसा विरूपे श्वेतो वाजीयायते अग्रे अह्नाम् जनिष्ठहिजेन्यो अग्रे अह्नाम् हितो हितेष्वरुषो वनेषु दमे दमे सप्तरत्ना दधानोऽग्निर्होतानिशसादायीयान् अग्निर्होतान्यसीदव्यजीयानुपस्थे मातुः सुरभा उलोके युवा कविः पुरुनिष्ठर्ता वा धर्ता कृष्टीनामुतमध्य इद्धः प्रणृत्यम् विप्रमद्धरेषु साधुमग्निम् होतारमीळते नमोभिः आयस्तता नरोदसी ऋतेन नित्यम् मृजन्ति वाजिनम् घृतेन मार्जाल्यो मृज्यते स्वेदमोनाः कविप्रशस्तो अतिथिः शिवो नाः सहस्रशृङ्गो वृषभस्तदोजा विश्वाङ्गग्ने सहसा प्रास्यन्यान् प्रसद्यो अग्ने अत्येष्यन्यानाविर्यस्मै चारुतमो बभूथ ईडेन्यो वपुष्यो विभावाः प्रियो विशामतिथिर्मानुषीणाम् तुभ्यम् भरन्ति क्षितयो जविष्ठबलिमग्ने अन्तित ओतदूरात् आभन्दिष्ठस्य सुमतिम् चिकिद्धि बृहत्ते अग्ने महि शर्म भद्रम् आद्यरथम् भानुवो भानुमन्तमग्ने तिष्ठ यजतेभिः समन्तम् विद्वान् पथीनामुर्वा अन्तरिक्षमेह देवान् विनद्याय वक्षे अवोचामकवये मेध्याय वचो वन्दारुवृषभाय वृष्णे गविष्ठिरो नमसा स्तोममग्नौ दिवि एव रुक्ममुरुव्यञ्जमश्रेत् कुमारम् मातायुपतिः समुग्धम् गुहा बिभर्ति न ददाति पित्रे अनेकमस्य न विनज्जनाः सः पुरः पश्यन्ति निहितमरतौ कमेतन्तम् युवते कुमारम् वेशे बिभर्षि महिषे जजान पूर्वीर्गर्भः शरदो ववर्धा पश्यन् जातम् यदसूदमाता हिरण्यदन्तम् शुचिवर्णमारात् क्षेत्रादपश्यमायुधाभिमानम् ददानो अस्मा अमृतम् विप्रक्वत् किम् मामनिन्द्राः कृणवन्ननुक्थाः क्षेत्रादपश्यम् स नुतश्चरन्तम् सुमद्यूथन्न पुरुषोभमानम् तथा अगभ्रन्न जनिष्ठहिषः फलिग्नेरिद्युवतयो भवन्ति ये मे मर्यकम् विजवन्तगोभिर्न येषाम् गोपा अरणश्चिदासा यईञ्जगृभुरवते सृजन्ता जातिपश्व उपनश्चिकित्तान् वसाम् राजानम् वसतिञ्जनानामरातजोरिदधुर्मर्त्येषु ब्रह्माण्यत्रेरपतम् सृजन्तु निन्दितारो निन्द्यासो भवन्तु सुनश्चिच्छेपन्निदितम् सहस्राद्यूपादमुञ्चो अशमिष्टहिषः एवास्मदग्ने विमुग्धिपाशान् होतश्चिकित्त इहतो निषद्य ऋणीयमानो अपहिमदय्येः प्रमे देवानाम् व्रतपा उवाच इन्द्रो विद्वाङ्गनुहित्वा च चक्षते नाहमग्ने अनुशिष्ट आगाम् विज्योतिषा बृहताभात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्मायाः सहते दुरेवाशिषीते शृङ्गे रक्षसे विनिक्षे उत स्वानासो दिविषन्तग्ने स्तिग्मायुधा रक्षसे हन्तवाउ मदे चिदस्य प्रवृजन्ति भामानमरन्ते परिबाधो अदेवीः एतन्ते स्तोमम् दुविजातविप्रो रथन्नधीरस्वपा अतक्षम् यदीदग्ने प्रतित्वन्दे बहर्याः स्वर्वतीरप एनाजयेम तु विग्रीवो वृषभो वा वृधानो शत्वा अर्यः समजातिवेदाः हितेमग्निममृता अवोचन् बर्हिष्मते मनवे शर्मयम् सद्धविष्मते मनवे शर्मयम् सत् त्वमग्ने वरुणो जायसे यत्त्वम् मित्रो भवसि यत्समिद्धः त्वे विश्वे सहसस्पुत्रदेवास्त्वमिन्द्रो दाशुषे मर्त्याय त्वमर्यमा भवसि यत्कनीनान्नामस्वधावम् गुह्यम् बिभर्षि अञ्जन्ति मित्रम् सुधितन्न गोभिर्यद्दम्पती समनसा कृणोषि तव श्रिये मरुतो मर्जयन्तरुद्रयत्ते जनिमचारुचित्रम् पदम् यद्विष्णोरुपमन्निधाजितेन पासि गुह्यन्नाम गोनाम् तव श्रिया सुदृशो देवदेवाः पुरोदधान अमृतम् सपन्त होतारमग्निम् मनुषो निषे दुर्दशस्यन्त उषिजः शंसमायोः न त्वद्धोता पूर्वो अग्ने यजीयान्न काव्यैः परो अस्ति स्वधावः
विशश्च यस्य अतिथिर्भवासि स यज्ञेन वनवद्देवमर्तान् वयमग्ने वनुयावत्तोतावसूयवो हविषा बुध्यमानाः वयम् समर्ये विदथेष्वह्नाम् वयम् राजा सहसस्पुत्रमर्तान् यो नागो अभ्येनो भरात्यधेदघमघशंसे दधात जहेचिकित्वो अभिषस्तिमेतामग्ने यो नो मर्चयति द्वयेन तामस्याव्युषिदेव पूर्वे दूतम् गृह्णाना अजजन्त हव्यैः संस्थेयदग्नहीयसे रजीणाम् देवो मर्तैर्वसुभिरिध्यमानः अपस्पृथिपितरय्योऽधिविद्वान् पुत्रो यस्ते सहसः सून ऊहे कदाचिकित्वो अभिचक्षसेनोऽग्नेः कदामृतजिज्ञातयासे भूरिणामवन्दमानो दधाति पितावसो यदि तज्जोषयासे कुविद्देवस्य सहसा च कालः सुम्नमग्निर्वनते वावृधानः त्वमङ्गजरितारय्यविष्ठविश्वान्यग्ने दुरितातिपर्षि स्तेना अदृश्यम् नृपभोजनासो ज्ञातकेतावृजिना अभूवन् इमे यामासस्त्वद्रिकभूवन्वसवे वाततिदागो अवाचि नाहायमग्निरभिषस्तयेनो नरीषते वावृधानः परादात् तामग्ने वसुपतिमसो नामभिप्रमन्दे अध्वरेषु राजन् त्वया वाजम् वाजयन्तो जयेमाभिष्यामरुत्सुतेर्मर्त्यानाम् अव्यवाडग्निरजरः पिता नो विभर्विभावा सुदृशीको अस्मे सुगार्हपत्याः समिशो दिदेह्यस्मद्र्या अक्संमिमेः श्रवांसि विशाङ्कविम् विष्पतिम् मानुषीणाम् शुचिम् पावकम् घृतपृष्ठमग्निम् इहोतारम् विश्वविदम् नगरिद्वे स देवेषु वनते वार्याणि जुषस्वाग्नहिडया सजोषायतमानो रश्मिभिः सूर्यस्य जुषस्वनः समिधम् जातवेद आच देवाह्नविरज्याय वक्षि दृष्टोदमो न अतिथिर्दुरोण इमन्नो यज्ञमुपयाहि विद्वान् विश्वा अग्ने अभियुजो विहत्या शत्रो यतामाभरा भोजनानि वधेन दस्युम् प्रहितातयस्वभयः कृण्वानस्तन्वे स्वाजैः पिपर्षयत्सहसस्पुत्रदेवान् सो अग्ने पाहि मृतमवाजे अस्मान् वयन्ते अग्न उक्थैर्विधेम वयम् हव्यैः पावकभद्रशोचे अस्मे रजिम् विश्ववारम् समिन्वास्मे विश्वानिद्रविणानिधेहि अस्माकमग्ने अध्वरञ्जुषस्व सहसः सूनोत्रिषधस्थहव्यम् वयम् देवेषु सुकृतस्याम शर्मणानस्त्रिवरोथेन पाहि विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिपर्षै अग्ने अत्रिवन्नमसा गृणानो ओस्माकम् बोध्यविता तनूना यस्वाहृदा कीरिणा मन्यमानो मर्त्यम् मर्त्योजो हवीमि जातवेदो यशो अस्मासु धेः प्रजाभिरग्ने अमृतत्तमस्याम् यस्मै त्वम् सुकृते जातवेद उलोकमग्ने कृणवस्योनम् अश्विनम् सपुत्रिणम् वीरवन्तम् गोवन्तम् रजिन्नशते स्वस्ति सुसमिद्धाय शोचिषे घृतम् तीव्रञ्जुहोतन अग्नये जातवेदसे नराशंसः सुषोदते मयि यज्ञमदाभ्यः कविर्हि मधुहस्त्यः ईडितो अग्नावहेन्द्रम् चित्रमिह प्रियम् सुखैरथेऽभिरूतये पूर्णम् रदा विप्रथस्साभ्या अर्का अनूषत भवानः शुभ्रसातये देवीर्द्वारो विश्रयध्वम् सुप्रायणा न ऊतये प्रप्रयज्ञम् वृणीतन सुप्रतीकेव यो वृथा जह्वीरतस्य मातरा दोषामुषा समीमहे वातस्य पत्नम् नीडितालैव्याहोतारामनुषः इमन्नो यज्ञमागतम् इडा सरस्वती महीतिस्रो देवीर्मयो भुवाः बर्हिस्येदन्तस्रिधाः शिवस्त्वष्टरिहागहि विभुः पोष उदत्मनाः यज्ञे यज्ञेन उदव यत्र वेत्थ वनस्पते देवानाम् गुह्यानामानि तत्र हव्यानि गामय स्वाहाग्नये वरुणाय स्वाहेन्द्राय मरुद्भ्याः स्वाहा देवेभ्यो हविः अग्निन्तम् मन्येयो सुरस्तञ्यन्ति धेनवाः अस्तमर्वन्त आशवोस्तन्नित्यासो वाजिन इषम् स्तोतृभ्य आभर सो अग्निर्यो वसुर्गृणे संयभाजन्ति धेनवाः समर्वन्तो रघुद्रुवः संसुजातासः सूरय इषम् स्तोतृभ्य आभर अग्निर्हि वाजिनम् विषेददाति विश्वचर्षणिः
अग्निराजे स्वाभुवं सप्रीतो यातिवार्यमिषं स्तोतृभ्य आभर आते अग्न इधीमहि द्युमन्तम् देवाजरम् यद्धस्याते पनीयसे समिद्धीतयदिद्यवीषम् स्तोतृभ्य आभर आते अग्नऋचा हविशुक्रस्य शोचिषस्पते सुष्टम् रस्मविष्पते हव्यवार्तुभ्यम् भूयत इषम् स्तोतृभ्य आभर प्रोत्ये अग्नयोग्निषु विश्वम् पुष्यन्ति वार्यम् ते हिन्विरेत इषण्यन्त्यानुषगिषम् स्तोतृभ्य आभर तवत्ये अग्ने अर्चयो महिम् राधन्तवाजिनाः ये पत्वभिः शफानाम् व्रजा पुरन्तको नामिषम् स्तोतृभ्य आभर नवानो अग्न आभर स्तोतृभ्यः सुक्षितेरिषाः ते स्यामय आदृतुस्तादोतासोदमेदम इषम् स्तोतृभ्य आभर उभेसुश्चन्द्रसर्पिषोदर्वे श्रीणीश आसने उतो न उत्पपूर्या उत्थेषु शपसस्पत इषम् स्तोतृभ्य आभर एवाम् अग्निमजुर्यमुर्गीर्भिर्यज्ञेभिरानुषग दधतस्मे सुवीर्यमुदत्यदाश्वश्वमिषम् स्तोतृभ्य आभर सखायः संवः संव्यञ्जमिषम् स्तोमम् चाग्नये वर्षिष्ठायक्षितीनामूर्जो नत्रे सहस्वते कुत्रा आचिद्यस्य समृतोर्नानरो नृषदने अर्हन्तश्चिद्यमिन्धते सञ्जनयन्ति जन्तवाः संयदिशो मनामहे संहव्यामानुषाणाम् उत द्युम्नस्य शवसऋतस्य रश्मिमाददे स्वस्मा कृणोति केतुमानक्तम् चिद्दूर आसते पावको यद्वनस्पतीन् प्रस्मामिनात्यजराः अपस्मयस्य वेषणे स्वेदम् पथिषु जुह्वति अभीमहस्वजेन्यम् भूमा पृष्ठे वरुरुः यम् मर्त्यः पुरुस्पृहम् विदद्विश्वस्य धायसे प्रस्वादनम् पितो नामस्ततातिञ्चिदाजवे सहिष्माधन्वाक्षितम् दाता न दात्या पशुः येष्मश्रुश्रुचितम् नृभुरनिभृष्टतविषे शुचिष्मयस्मा अत्रिवत्प्रस्वधिते वरीयते सुशूरसूतमाता क्राणायदा नशेभकम् आयस्ते सर्पिरासुते ग्नेशमस्तिधायसे ऐषुद्युम्नमुतश्रव आचित्तम् प्रत्येषु धाः इति चिन्मन्युमध्रिजस्तादा तमापुषुन्दते आदग्ने अपृणतोत्रिः सा सह्याद्दस्यो निशः सा सह्यान् पामग्नर्ताजवः समीधिरे प्रत्नम् प्रत्नास ऊतये सहस्कृत पुरुश्चन्द्रम् यजतम् विश्वधाय सन्दमो न सङ्ग्रहपतिम् वरेण्यम् त्वामग्ने अतिथिम् पूर्व्यम् विशः शोचिष्के सङ्ग्रहपतिम् निषेदिरे बृहत्केतुम् पुरुरूपम् धनस्पृतम् सुशर्माणम् स्वसञ्जरद्विषम् त्वामग्ने मानुषीरीडते विशोहोत्राविदम् विविचिम्रद्दधातमम् गुहासन्तम् सुभगविश्वदर्शतम् तु विश्वणसम् सुयजम् घृतश्रियम् त्वामग्ने धर्णसिम् विश्वधा भयङ्गीर्भिर्गृणन्तो नमसोपसेदिम स नो जुषस्व समिधानो अङ्गिरो देवो वर्तस्य यशसा सुदेतिभिः त्वमग्ने पुरुरूपो विषेविषेवयो दधासि प्रत्नथा पुरुष्टुत पुरोण्यन्नासहसा विराजसि त्विषिः साते दित्विषाणस्य नाधृषे त्वामग्ने समिधानम् यविष्ठ्य देवादूतम् चक्रिरे हव्यवाहनम् उरुज्रयसङ्कृतयोरिमाहुतम् तेषम् चक्षुर्दधिरे चोदयन्मति त्वामग्ने प्रतिभ आहुतम् कृतैः स्वम् नायवः सुषमिधा समीधिरे सभावृधान ओषधीभिरुक्षितो ओभिज्रयांसि पार्थिवा वितिष्ठसे इति तृतीयाष्टके अष्टमोऽध्यायः।